ॐ जातवेदसे सुनवामसोमराति यतो निदहातिवेदः स नपर्षदति दुर्गाणि विश्वानाविवसिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तिं वैरोचनीं कर्मफले सुजुष्टा आं दुर्गान् देवे प्रपद्ये सुतरसितरसे नमः अग्नेतुं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वे बहुला उर्वे भवातो भवातोकायतनयायसंयोः विश्वानि विश्वानिनो दुर्गः जातवेदसिन्धुं न नामादुरिता अग्ने अत्रिवन्मनसा गृणान अस्माकं बौद्धविता तनूना आं प्रतनाचितगु सहमानमुग्रमग्निह्व परमसदस्तात् स न पर्षदति दुर्गाणि विश्वाक्षामद्देवोऽदुरितात्तिग्निः प्रत्नोषि कमीढ्यो अद्वरे शसनाच्च होता नवमे शस्ये स्वां च आग्नेतनुवं विप्रयस्मासमुभ्यञ्च सौभगमायजस्वा गोपीर्जुष्टमयुजोनिषिक्तं तवे इन्द्रविष्णोरनुसञ्चरेमा नाकस्य पृष्टमभिसंवसानो वैष्णवीं